हरंगमानभ यस्य क्षयाय दिन्वता आवोजनेता जनः हिरण्यवर्णाशुषयत्पावक यासुधातः कश्यपोयास्पिन्द्रः अग्निया गर्भं दधिरे विरूपास्तान आपश्यद्गुत्यो नाभवन्तो वरुणो याति मध्ये सत्यामृते अवशञ्जनाम् मधुस्तुतस्तुतया पावकास्तान आपश्यद्गुत्यो नाभवन्तो देवादिवि कृण्वन्ति आप्यायस्वसमेतुते ऐवदस्सोमवृष्णीयम् भवावाजस्य संगते पुरोहितं यज्ञस्य देववृत्तिजम् ओदारं रत्नदातवम् सत्योदादं प्रपद्यामि सत्योदादाय भैरवो नमः भवे भवेनादि भवे भवस्वमान् भवोद्भवाय नमः ॐ भद्रं कर्णे विष्णुनगामदेवा भद्रं पश्येमाक्षभिर्यजत्राः हिरैरङ्गैस्तुष्टुवागन्धस्तनोभिः विजयेम नमः ब्रह्मणि नमस्देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि तमभावादिशं सत्यमभादिश तन्मामावेद भक्तारमावीद भवति आवीत् भक्तारम् ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद हृदयः त्रिसप्तसविधकृताः यत्यन्तं भाना अबद्धं पुरुषं भजम् यद्यं परिषप्रोक्षन् पुरुषं ध्यानमकृतः देवा अजन्त साध्यार्धश्चये सर्वमुदः आरण्यान् ग्राम्याश्च ये छन्दागुंसयग्निरे तस्मादश्वाजायन्त गावो अजग्निरे तस्माद यत्पुरुषं विदुः मोहङ्गिमस्य को बाहो ब्राह्मणोऽस्य मुखमासीत् पूरोदरस्य यद्वैश्यः चन्द्रमा मनसो जातः मुखादिन्द्रश्चाग्निश्च नाभ्या आसीदन्तरिक्षम् पप्यद्दिशश्रोत्रात् वेदाहमेतं पुरुषं महान्तम् नित्यवर्णं तव सस्तु भारे सर्वाणि रूपाणि विचित्य लीलः कृत्वा विवधन्यधास्ते प्रप्रतिभां प्रतिशतस्रः त्वमेवं विद्वान् अमृतः भवति पन्था अजडवान्यासं देहनाकं महिमानं सदन्ते पूर्वे साध्याः सन्ति देवाः अभ्यस्तम्बोध पृथिव्ये यथाश्च तस्य पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तव सत्परस्तात् तमेवं विद्वान् अमृतः भवति नान्यपन्था विद्यते जनाय प्रजापतिश्च गर्भे अन्तः जायमाना बहुधा विजायते तस्य लीलापरिजानन्ति योनिम् नक्षत्राणि रूपम् अश्विनौ व्याप्तम् ऐच्छं मनिजानः सर्वं मनिजानः गातं यज्ञाय दैवे तद्विरस्तुनः
स्वन्दिगातुपेशजम् अस्तुद्भिपदे सञ्जदुष्पदे शान्ति शान्ति शान्तिः ओम महामायितासी प्रसन्नवार्वती समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः अथा क्षीरादधि घृतामुदस्तानं समर्पयामि ओम स्वादपवस्मदित्यागन्महे स्वामित्राय स्वामेतनाम्ने मित्राय वरुणाय वायवे बृहस्पतये मधुभागम् अदाभ्यः ओम ऋषेत्तो वायवस्तु देवोपस्थितात्मनात्मचिद्रेण पवित्रेण सूर्यस्य काण्डात् परोहं देव परजः परे देवानादूर्वे प्रथमसहस्रेण दशेन च शतेन प्रथनोऽसि विलोहसि अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे पार्वती समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः शक्करस्नानं समर्पयामि शक्करस्नानाङ्घ यथा फलोदकस्तपने विनियोगः पदेरिवाविनश्ये यथागन् रजः सचतान्नश्चीपतिः परं प्रत्य अनपरे निबन्धाङ्गस्यै स्वैतरो देवयानात् पदे शृण्वते ते ब्रवीमानप्रजागम् प्रेरिषोर्मोदवीरात् एते समैदं पाशामृत्याय अन्तवे यज्ञस्य मायया सर्वानवजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा फलापुष्पायाश्च पुष्पिणी पदे प्रचोदास्तानामुच्यन्तं वसः ॐ शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः प्रसन्न पार्वती समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः अथा फलोदकस्नानं समर्पयामि फलोदकस्नानाङ्घ आचमनं समर्पयामि सर्वदेवानां गोपोऽयं प्रतिष्ठितः समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः दिव्यपरिमळ धूपमाग्रापयामि स्थापिन प्रत्यक्षदीपं दर्शयामि धूपदीपान्तरमध्ये ओधनमद्भृपदे परमेष्टिवायेषः यतो धनः परमामेवैर्गश्रियं गमयते यं तनतयो वर्षन्तु वर्धन्याः सुविप्पलावोषधयो भवन्तो वृक्षवदा येषां राजा भूयात् पार्वती समेत काशी विश्वेश्वर स्वामिने नमः अथा नारङ्गफलमहानैवेद्यं समर्पयामि शुष्कफलमहानैवेद्यं समर्पयामि ॐ कैलासशिखरे रम्ये शङ्करस्य शिवालये तन्मे मनः शिवसङ्कल्पमस्तु आवाय प्रसन्नपार्वती समेत काशी विश्वेश्वर स्वामिने नमः मङ्गलनीराजनं दर्शयामि याजनान्तरमध्ये आचमनं समर्पयामि शिवदेवता प्रसन्नपार्वती समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः फलपञ्चामृतस्नानं समर्पयामि फलपञ्चामृतस्नानाय तत्पुरुषाय विद्महे महादेवाय धीमहि रुद्र प्रचोदयात् सदाशिवदेवता प्रसन्नपार्वती समेत काशी विश्वेश्वर स्वामी देवता गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीषिणीः ईश्वरेगुं सर्वभूतानां स्वामियोपक्वये श्रियम् ॐ मनसः काममाकोऽथिं भाचस्तस्य वशीमहे पशूनां रूपमन्नस्य वैश्रेयतां यशः समेन प्रजा भूता भजसम्भवकर्धमा श्रियं वासय मे कुले मातयं पुरुषानहं महालक्ष्मी च विद्महे विष्णुभक्तै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् ॐ अस्य रुद्रस्य पृष्ठस्य अघोरऋषिः अष्टचन्दः सङ्घर्षमूर्तिस्वरूपो योऽधमादित्यः पुरुषस्य एष रुद्रो देवता
नमः शिवायेति बीजं शिवतरायेति शक्तिः श्री सांब सदा शिवदेवता प्रसादवृद्धर्थे प्रसन्नपार्वत्यां नमः दशपूर्णमासात्मने रजनीभ्यां नमः मासात्तरे मध्यमाभ्यां नमः नैरुद्रात्मने गर्भस्त्राभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दशपूर्णमासात्मने सुते स्वाहा ज्ञानमासात्मने शिखाय नैरुद्रात्मने कौचाय ज्योतिष्मात्मने त्रयाय विष्णु सर्वमित्रात्मने त्राय भूर्भुवस्वरो विधिबन्धः ध्यानम् पाताल नमस्तलान्त पवन ब्रह्माण्डमादिस्तुर ज्योतिष्पाणिकलिङ्गमौलिवसत्पूर्णेन्दुवातामृतैः अशोका पृथ्वी कवीशमनिशं रुद्रानुवाकाञ्जमय ध्यायेदेव ससिद्धये द्रौपदं विप्रो विजम्पेदितम् ब्रह्माण्डत्यात्तदेश्चमे वस्यश्चमे यश्चमे भगश्चमे द्रविडञ्चमे इन्द्राचमे दत्ताचमे क्षेमश्चमे द्विजमे विश्वञ्चमे वाच्चमे संविच्चमे ज्ञानञ्चमे दोच्चमे दोच्चमे धीरञ्चमे लयञ्चमे अतञ्चमे अमृतञ्चमे विश्वञ्चमे रामेश्चमे जीवाच्चमे जेन्काय त्वञ्चमे मित्रञ्चमे वयञ्चमे सुकञ्चमे धीरञ्चमे दोषाचमे सुधीरञ्चमे ॐ शान्तिः शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यो दोदशमे नमः अस्तुतन्वने बाहुभ्यां सदे नमः या तैष शिवतमा शिवं बभूवदे ततः शिवाचरभ्याय नमद्यानो रुद्रमणया या ते रुद्रशिवातनोर्वगोरा पापकाशिनी तया नस्तनवाशन्तमया गिरिशन्ताभिजागशे यामिषं गिरिशन्तैभिवशस्तवे शिवाङ्गिरितदां कुर्मायिकं ते पुरशुजगदा आद्यादान्यः असौ यस्तां ब्राह्मणोतपरसमङ्गलः ये जे भागमृद्राभिजादिक्षुषिदासास्तुतो वैशाखमेणीमहे असव्यावसर्पनीलग्रीवमे नमः नमस्ते स्तवकं विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः सेनान्ये दिशाञ्चपदये नमो नमः वृक्षेभ्यो ऋकेशेभ्यः पशूनांपदये नमो नमः तस्मिन्द्राय श्रीमते पतीनांपदये नमो नमः वपुषाय व्याधिने नानांपदये नमो नमः ऋकेशाय लोपवेदिने पुष्टानांपदये नमो नमः भवस्य हेत्रे जगदांपदये नमो नमः रुद्राय दाविने क्षेत्राणांपदये नमो नमः सूताय अन्त्यवदानांपदये नमो रोहिताय स्तपदये वृक्षाणांपदये नमो नमः मन्दिरे वाणिजाय वृक्षाणांपदये नमो नमः बोन्तये वालिवस्वदाय श्रीनांपदये नमो नमः चेत्कोशाय क्रन्दे देवतेनांपदये नमो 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 जदेवरिञ्जते स्थायुनांपदये नमो नमो जैनवे भद्राय रत्यानांपदये नमो नमः स्काभ्योजगागं सभ्योमुष्टदांपदये नमो नमः स्मभ्यो रक्तन्द्रव्यवृद्धानांपदये नमो नमो श्रीशने गिरिजाय कुञ्जानांपदये नमो नमः विष्मभ्यो तन्माविभ्यश्च वो नमो नमः तन्मानेभ्यः प्रधानेभ्यश्च वो नमो नमः आयुष्यभ्यश्च वो नमो नमः सत्याविद्यभ्यश्च वो नमो नमः आदिनेभ्यश्च वो नमो नमः स्वभ्यो जागृभ्यश्च वो नमो नमः सिद्धभ्योदावद्भ्यश्च वो नमो नमः समापदिभ्यश्च वो नमो नमः एतभ्यश्च वो नमो नमः सक्षभ्योऽकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः शुक्रभ्यो दन्तभ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः नमः भवाय च रुद्राय च नमः शर्वाय च प्रजापतये च नमो नीलग्रीवाय च निकटाय च नमः कवर्धिने च प्रीतकेशाय च नमः सहस्राक्षाय च शतमने च नमः विष्टाय च नमः मेरुत्तमाय च जपते च नमो दुन्दुभ्याय च अनन्याय च नमो दुष्टवे च प्रमुषाय च नमो दूताय प्रेताय च नमो निषङ्गिने च शिवपते च नमस्ते च फेताय विजने च नमः स्वायुधाय च सन्मने च नमः स्तुत्याय च पत्याय च नमः काट्याय च दीप्याय च नमः सोध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमः मोस्याय च वत्स्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमः वात्याय च रेष्ट्याय च नमः वातव्याय च वातपाय च हर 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 स्तोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पुष्पतये च नमः भीमाय च नमः अग्रेवदाय च दूरे नमः हिरण्याय च पर्वत्याय च नमः किकं शिलाय च क्षेदाय च नमः कपर्जिने च घोष्ट्याय च धृत्याय च नमः कल्प्याय च केत्याय च नमः काट्याय च वरेष्ठाय च नमः दय्याय च वेष्ट्याय च नमः पागुसव्याय च रस्याय च नमः ये येऽन्तरिक्षे ये दिवे यामन्नं वातो वर्षमश्वते द्वादश प्राचीन दशसप्तति दशोदीचि दशोद्वादशे सहस्रमय कम्पाशां मृत्योर्मुक्त्याय हन्तवे यज्ञसमाय्या सर्वारमे जामहे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मुद्गर्मे बाहे शिवो
ओम बलञ्च म ओजश्च मे साच्च म आयुश्च मे जराच्च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगुंस च मे शरीराणि च मे दैत्यं च म आधिपत्यं च मे मन्युश्च मे वामश्च मे मच्च मे मच्च मे जीवा च मे महिमा च मे प्रतिमा च मे पुष्पा च मे चतुर्मासात्मने स्वाहा चातुर्मासात्मने शिखाय विषिता नैनोदात्मने गोजायहं ज्योतिष्मात्मने त्रयाय विषिता सर्वपुत्रात्मने अस्त्राय विषिता भूर्भुवस्वरं इति दिग्बन्धः ध्यानम् ॐ सद्यो जातं प्रपद्य